नमः। अस्मत् गुरु परंपराये नमो नमः। अस्मत् गुरुं अस्मत् परंपरायै नमो नमः। पर पेंसिल आमा मारो अवाज पाछो आवे। पतला रिजिन हाँ अथ प्रथमं कांडम अथ प्रथमं काण्डम्। कांडम टोटल त्रण वक्त बोलवानो छे। बे ओके वक्त आयुष तू बोल, सारू। एक वक्त आकाश। आम ओके यस्य ओके। ज्ञान यस्य ज्ञान यस्य ज्ञान यस्य हाँ, जो बंधन उच्चारण खोटू छे। ज्ञा जे संयुक्त अक्षर छे बरोबर। ग अने य ज्ञान जॉइंट शब्द छे, एटले जॉइंट शब्द हमेशा प्रेस करीने बोलवानो, थोड़ो एना ऊपर भार आपवानो। यस्य ज्ञान यस्य ज्ञान यस्य ज्ञान यस्य यस्य ज्ञान दया सिंधो दया यस्य सिंधो दया सिंधो दया सिंधो दया सिंधो सिंधो हो, विषय को बोलियो दया दया सिंधो हो। यस्य ज्ञान दया सिंधो यस्य ज्ञान दया यस्य ज्ञान सिंधो हो। दया सिंधो हो यस्य ज्ञान दया सिंधो हो हेलो। अगाधस्या रगा र नहीं, अब पहले विसर्ग धस्या बोली गया ना, एटले र नहीं बोलवानो। कॉमन से है, आटली सामान्य बुद्धि चाली जो है। विसर्ग अगाधस्या रानो आवे। ओके। यस्य ज्ञान दया सिंधो हो अगाधस्या अगाधस्या यस्य अगाधस्या ज्ञान सिंधो हो अगाधस्या नघा गुणा नघा गुणा नघा गुणा गुणा अगाधस्या नघा गुणा अगाधस्या नघा गुणा अगाधस्या नघा गुणा। हा महाप्राण छे। घा ध पर महाप्राण छे। आ सामान्य भूल हाँ ने मार्ग कपाई जाए, आटली ध्यान राखवू पड़े। महाप्राण अल्प प्राण संयुक्त वर्ण आम यस्य अगाध गुणा ज्ञान दया सिंधो रगाधस्या नघा गुणा यस्य ज्ञान दया सिंधो रगाधस्या नघा गुणा। यस्य ज्ञान यस्य दया सिंधो रगाधस्या नखा गुणा गुणा हाँ विसर्ग बोलो गुणा
सेव्यताम। सेव्यताम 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 अक्षयो धीराः। अक्षयो धीराः अक्षयो धीराः अक्षयो હવે આખું જોઈન્ટ કરી દઉં છું। સેવ્યતામ અક્ષયો ધીરાહ। સેવ્યતામક્ષયો ધીરાહ સેવ્યતામક્ષયો ધીરાહ અક્ષયો ધીરાહ। સશ્રિયે સશ્રિયે સશ્રિય નહીં, શ્ર સંયુક્ત અક્ષર છે, તો બોલું એમાં ધ્યાન આપો। સશ્રિય। સશ્રિયે હા સશ્રિયે ચામૃતાય ચ। ચામૃતાય ચ ચામૃતાય ચ ચામૃતાય ચામૃતાય સશ્રિયે ચામૃતાય ચ સશ્રિયે ચામૃતાય ચ ચામૃતાય ચ સેવ્યતામક્ષયો ધીરાહ। સેવ્યતામક્ષયો ધીરાઃ સશ્રિયે ચામૃતાય ચ। સમાહૃત્યાન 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 તંત્રાણી। તંત્રાણી સમાહૃત્યાન્યતંત્રાણી સમાહૃત્યાન્યતંત્રાણી સંક્ષિપ્તૈહી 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 પ્રતિસંસ્કૃતૈહી। પ્રતિસંસ્કૃતૈહી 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 સમાહૃત્યાન્યતંત્રાણિ સંક્ષિપ્તૈઃ પ્રતિસંસ્કૃતૈઃ।
समाहृत्यानि तन्त्राणि संक्षिप्तैः प्रतिसंस्कृतैः समाहृत्यानि तन्त्राणि संक्षिप्तैः प्रतिसंस्कृतैः समाहृत्यान्यतन्त्राणि संक्षिप्तैः प्रतिसंस्कृतैः। जो संक्षिप्त ही तई मा आई स्वर वर्ण संभला है तुमने। हाँ हाँ तो फिर से स्वर वर्ण ने बोलवाना ना संक्षिप्त प्रति आई पास थोड़ा लंबा हो जाइए। संक्षिप्त समाहृत्यानि तन्त्राणि संक्षिप्त संपूर्णमुच्यते नामलिंगानुशासनम् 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 संपूर्णमुच्यते वर्गैर्नामलिङ्गानुशासनम् संपूर्णमुच्यते योगिर् संपूर्णमुच्यते वर्गैर्नामलिङ्गानुशासनम् संपूर्णमुच्यते वर्गैर्नामलिङ्गानुशासनम् यस्य कृतासिं तदाधस्यानकागुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च समाहृत्यान्यतन्त्राणि संक्षिप्तैः प्रतिसंस्कृतैः सम्पूर्णमुच्यते वर्गैर्नामलिङ्गानुशासनम् यस्य ज्ञानदया सिन्धो रगाधस्य नघा गुणाः सेव्यतामक्षयो धीरा सश्रिये चामृताय च समाहृत्यानि तन्त्राणि संक्षिप्तैः प्रतिसंस्कृतैः सम्पूर्णमुच्यते वर्गैर्नामलिङ्गानुशासनम् एक और बॉर्डर बनाते साइड में उसके आकार। यस्य ज्ञानदया सिन्धो रगाधस्यानगागुणाः सेव्यतामक्षयो धीराः सश्रियैचामृताय च समाहृत्यान्यतन्त्राणि संक्षिप्तैः प्रतिसंस्कृतैः सम्पूर्णमुच्यते वर्गे नामलिङ्गानुशासनम्।
प्रायशो रूप भेदेना साहचर्याच्च डबल च है साहचर्याच्च कुत्रचित साहचर्याच्च कुत्रचित साहचर्याच्च कुत्रचित साहचर्याच्च कुत्रचित स्त्री पुंसकं ज्ञेयम् स्त्री पुंनपुंसकं ज्ञेयम् स्त्री पुंनपुंसकं ज्ञेयम् स्त्री पुंसकं ज्ञेयम् तद्विशेष तद्विशेषविधेः क्वचित् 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 तद्विशेषविधेः क्वचित् प्रायशो रूपभेदेन साहचर्याच्च कुत्रचित् स्त्रीपुं नपुंसकं ज्ञेयं तद्विशेषविधेः क्वचित् प्रायशो रूपभेदेन साहचर्या च कुत्रचित् स्त्रीपुं नपुंसकं ज्ञेयं तद्विशेषविधेः क्वचित् प्रायशो रूपभेदेन साहचर्याच्च कुत्रचित् स्त्री दीर्घ से स्त्री पुं स्त्री दीर्घ से ध्यान रखो स्त्री पुं पुंसकं ज्ञेयं तद्विशेष विधेः क्वचित् वेदाख्यानाय वेदाख्यानाय नद्वन्द्वो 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 वेदाख्यानाय नद्वन्द्वो भेदाख्यानाय नद्वन्द्वो नैकशेषो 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 न शङ्करः न शङ्करः न शङ्करः न शङ्करः नैकशेषो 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 न शङ्करः
નદ્વંદ્વો, દ્વ સંયુક્ત અક્ષર છે એને ભાર આપવાનો, નદ્વંદ્વો. ઓકે. ભેદાખ્યાનાય નદ્વંદ્વો નૈકશેષો ન સંકરઃ. ભેદાખ્યાનાય નદ્વંદ્વો નૈકશેષો ન સંકરઃ. ભેદાખ્યાનાય નદ્વંદ્વો નૈકશેષો ન સંકરઃ. ભેદાખ્યાનાય નદ્વંદ્વો નૈકશેષો ભિન્ન. કૃતોત્ર લિંગાનામ ભિન્ન કૃતોત્ર ભિન્ન લિંગાનામ અનુક્તાનામ ક્રમાદૃતે. અનુક્તાનામ ક્રમાદ્યતે. અનુક્તાનામ ક્રમાદ્યતે. નુક્તાનામ ક્રમાદ્યતે. કૃતોત્રભિન્નલિંગાનામનુક્તાનામ ક્રમાદ્રુતે. દ્યતે નથી આકાશ, દ્રુતે. કૃતોત્રભિન્નલિંગાનમનુક્તાનામક્રમાદ્રુતે. કૃતોત્રભિન્નલિંગાનામનુક્તાનામ કૃતોત્રભિન્નલિંગાનમનુક્તાનામક્રમાદ્રુતે. કૃતોત્રભિન્નલિંગાનામનુક્તાનામક્રમાદ્રુતે. બે વખત આયુષ બોલે, એક વખત આકાશ, એવી રીતે લાઇનસર બોલો, નકર ઉચ્ચારણ બગડી જશે. ઓકે ઓકે. નકર આયુષ બે વખત બોલો, બે વખત આકાશ, એવી રીતે બોલો. સારું ઓકે સારું. એટલે 10 મિનિટ છે. ભેદાખ્યાનાય નદ્વંદ્વો નૈકશેષો ન સંકરઃ. કૃતોત્રભિન્નલિંગાનામનુક્તાનામ ક્રમાદ્રુતે. ભેદાખ્યાનાય નદ્વંદ્વો નૈકશેષો ન સંકરઃ. કૃતોત્ર ભિન્નલિંગાનામનુક્તાનામ ક્રમાદ્રુતે. ભેદાખ્યાનાય નદ્વંદ્વો નૈકશેષો ન સંકરઃ. કૃતોત્ર ભિન્નલિંગાનામનુક્તાનામ ક્રમાદ્રુતે. ભેદાખ્યાનાય નદ્વંદ્વો નૈકશેષો ન સંકરઃ. કૃતોત્રભિન્નલિંગાનામનુક્તાનાં ક્રમાદ્રુતે. ભેદાખ્યાનાય નદ્વંદ્વો નૈકશેષો ન સંકરઃ. કૃતોત્રભિન્નલિંગાનામનુક્તાનાં ક્રમાદ્રુતે. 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 પ્રાયશો રૂપ ભેદેન સાહચર્યાચ કુત્રચિત્. સ્ત્રી પુંનપુંસકં જ્ઞેયં તદ્વિશેષ વિધેય ક્વચિત્.
नैकशेषो न प्रायशो रूपभेदेन साहचर्या च कुत्रचित् स्त्री संकरः पुं नपुंसकङ्गेयं तद्विशेषविदेः क्वचित् भेदाख्यानाय नद्वन्द्वो नैकशेषो न संकरः कृतोऽत्र भिन्नलिङ्गानामनुक्तानां क्रमाद्धृते प्रायशो रूपभेदेन साहचर्या च कुत्रचित् स्त्री पुंनपुंसकङ्गेयं तद्विशेषविदेः क्वचित् भेदाख्यानाय नद्वन्द्वो नैकशेषो न संकरः कृतोऽत्र भिन्नलिङ्गानामनुक्तानां क्रमाद्धृते प्रायशो रूपभेदेन साहचर्याच्च कुत्रचित् स्त्रीपुं नपुंसकं ज्ञेयं तद्विशेषविदेः क्वचित् भेदाख्यानाय नद्वन्द्वो नैकशेषो न संकरः कृतौ त्रभिन्नलिङ्गानामनुक्तानां प्रमाद्यते प्रायशो रूपभेदेन साहचर्याच्च कुत्रचित् स्त्रीपुं नपुंसकं ज्ञेयं तद्विशेषविदेः क्वचित् भेदाख्यानाय नद्वन्द्वो नैकशेषो न संकरः कृतौ त्रभिन्नलिङ्गानामनुक्तानां प्रमाद्यते त्रिलिङ्ग्यां त्रिष्विति पदम् त्रिलिङ्ग्यां त्रिष्विति पदम् त्रिह्रस्व त्रिलिङ्ग्यां ह्रस्वसे त्रिष्विति पदम् ह्रस्व त्रिसे त्रिलिङ्ग्यां त्रिष्विति पदम् त्रिलिङ्ग्यां त्रिष्विति पदम् मिथुने तु द्वयोरिति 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 त्रिलिङ्ग्यां त्रिष्विति पदं मिथुने तु थिथु महाप्राण मिथुने तु द्वयोरिति त्रिलिङ्ग्यां त्रिष्विति पदं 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 मिथुने तु द्वयोरिति निषिद्धलिङ्गं शेषार्थम् निषिद्धलिङ्गं शेषार्थम् निषिद्धलिङ्गं शेषार्थम् निषिद्धलिङ्गं शेषार्थम् निषिद्धलिङ्गं शेषार्थम् पन्ताथादिनपूर्वभाक् त्वन्ताथादिनपूर्वभाक् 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 निषिद्धलिङ्गं शेषार्थं त्वन्ताथादिनपूर्वभाक्
निषिद्धलिङ्गं शेषार्थं त्वन्ताथादिन पूर्वभाक् निषिद्धलिङ्गं शेषार्थं त्वन्ताथादिन पूर्वभाक् निषिद्धलिङ्गं शेषार्थं त्वन्ताथादिन पूर्वभाक् निषिद्धलिङ्गं शेषार्थं त्वन्ताथादिन पूर्वभाक् त्रिलिङ्ग्यां त्रिष्वितिपदं मिथुने तु द्वयोरिति निषिद्धलिङ्गं शेषार्थं त्वन्ताथादिनपूर्वभाक् त्रिलिङ्ग्यां त्रिष्वितिपदं मिथुने तु द्वयोरिति निषिद्धलिङ्गं शेषार्थं त्वन्ताथादिनपूर्वभाक् त्रिलिङ्ग्यां त्रिष्वितिपदं मिथुने तु द्वयोरिति निषिद्धलिङ्गं शेषार्थं त्वन्ताथादिनपूर्वभाक् त्रिलिङ्ग्यां त्रिष्वितिपदं मिथुने तु द्वयोरिति निषिद्धलिङ्गं शेषार्थं त्वन्ताथादिन पूर्वभाक् त्रिलिङ्ग्यां त्रिष्वितिपदं मिथुने तु द्वयोरिति निषिद्धलिङ्गं शेषार्थं त्वन्ताथादिन पूर्वभाक् एदाख्यानाय न द्वन्द्वो नैकशेषो न संकरः कृतोऽत्र भिन्नलिङ्गानामनुक्तानां क्रमादृते त्रिलिङ्ग्यां त्रिष्विधिपदं मिथुने तु द्वयोरिति निषिद्धलिङ्गं शेषार्थं त्वन्ताथादितपूर्वभाक् भेदाख्यानाय न द्वन्द्वो नैकशेषो न संकरः कृतोऽत्र भिन्नलिङ्गानामनुक्तानां क्रमादृते त्रिलिङ्ग्यां त्रिष्वितिपदं मिथुने तु द्वयोरिति निषिद्धलिङ्गं शेषार्थं त्वन्ताथादिनपूर्वभाक् भेदाख्यानाय न द्वन्द्वो नैकशेषो न संकरः कृतोऽत्र भिन्नलिङ्गानामनुक्तानां क्रमाधृते त्रिलिङ्ग्यां त्रिष्वितिपदं मिथुने तु द्वयोरिति निषिद्धलिङ्गं शेषार्थं त्वन्ताथादिनपूर्वभाक् भेदाख्यानाय न द्वन्द्वो नैकशेषो न संकरः कृतोऽत्र भिन्नलिङ्गानामनुक्तानां क्रमाधृते